अथ श्री अश्वत्थनारायणस्तोत्रम्। समस्तसन्मङ्गलदायकाय प्रपन्नतापत्रयनाशकाय नमोऽस्तु ते सन्नतपालकाय अश्वत्थनारायणपादपाय नित्यस्वरूपाय निरामयाय सतां शरण्याय दयामयाय समाश्रितानां सुरपादपाय नमोऽस्तु ते देवसमर्चिताय अनन्तकल्याणगुणैकदाम्नः विष्णोस्वरूपाय सदाशिवाय समस्तवृक्षान्वयनायकाय अश्वत्थवृक्षाय नमो नमस्ते। खगैर्मृगैर्वानरकिं नरैश्च सुरैर्नरैर्योगिवर्यै मुनीन्द्रैः तपस्विभिः किं पुरुषैश्च नित्यं समाश्रितायास्तु ततिर्नतीनां ददाति सौख्यं प्रणतो विनम्रं निहन्ति दुःखं विनुतप्रपन्नः करोति धन्यं निजभक्तवृन्दं नमामि भक्त्या तमनादिवृक्षम् यन्मूलभागे कमलोद्भवोजो यन्मध्यभागे कमलाप्रियश्च यदग्रभागे कमलेशमित्रः समाश्रयेतं तरुवंशनाथं समस्तवृन्दारकवासभूमिः महोषधीनामयमेव राजा विहङ्गमानां सुखवासभूमिः।